ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। आज हामी प्रथम अध्यायको 41 श्लोकदेखि लिएर सम्पूर्ण प्रथम अध्याय गर्नेछौँ है। अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रियः स्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय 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 जायते वर्णसंकरः जायते वर्णसंकरः जायते वर्णसंकरः जायते वर्णसंकरः जायते वर्णसंकरः जायते वर्णसंकरः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः अगाडि बढौँ। संकरो नरकायैव संकरो नरकायैव संकरो नरकायैव संकरो नरकायैव संकरो नरकायैव संकरो नरकायैव कुलघ्नानां कुलस्य च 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 संकरो नरकायैव कुलघ्नानां कुलस्य च संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषाम् पतन्ति पितरो
ह्येषाम् पतन्ति पितरो ह्येषाम् पतन्ति पितरो ह्येषाम् पतन्ति पितरो ह्येषाम् पतन्ति पितरो ह्येषाम् लुप्तपिण्डोदकक्रियाः लुप्तपिण्डोदकक्रियाः क्रियाः क्रियाः लुप्तपिण्डोदकक्रियाः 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 पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः पतन्ति पितरो ह्येषाम् लुप्तपिण्डोदकक्रियाः शङ्करो नरकायैव कुलघ्नानां कुलस्य च शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः पतन्ति पितरो ह्येषाम् लुप्तपिण्डोदकक्रियाः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषाम् लुप्तपिण्डोदकक्रियाः क्रियाः क्रियाः दोषैरेतैः कुलघ्नानां दोषैरेतैः कुलघ्नानां दोषैरेतैः कुलघ्नानां दोषैरेतैः कुलघ्नानां दोषैरेतैः कुलघ्नानां दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः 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 दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः कुलधर्मशाश्वताः कुलधर्माश्च शाश्वताः कुलधर्मशाश्वताः कुलधर्माश्च शाश्वताः कुलधर्मशाश्वताः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः शाश्वताः
दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः दोषैरेतैकुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उस्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वतः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः दोषैरेतैकुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वतः उत्सन्नकुलधर्माणाम् उत्सन्नकुलधर्माणाम् मनुष्याणां जनार्दन मनुष्याणां जनार्दन उत्सन्नकुलधर्माणाम् मनुष्याणां जनार्दन उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो नरके नियतं वासो नरके नियतं वासो भवतीत्यनुशुश्रुम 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 नरके नियतं वासो भवतीत्यनुशुश्रुम नरके नियतं वासो भवतीत्यनुशुश्रुम उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम सुंदर। अहो बत महत्पापं
अहो बत महत्पापं अहो बत महत्पापम् अहो बत महत्पापं अहो बत महत्पापम् कर्तुं व्यवसिता वयं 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 कर्तुं व्यवसिता वयम् अहो बत महत्पापं कर्तुं व्यवसिता वयं अहो बत महत्पापं कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन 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 हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः मुद्यताः मुद्यताः हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः अहो बत महत्पापं कर्तुं व्यवसिता वयम् अहो बत महत्पापं कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यद्राज्यसुखलोभेन हन्तुं अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः अहो बत महापापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकार यसलाई हामीले यदि माम प्रतिकारम भन्न पनि सक्छौँ ल। त्यहाँ बिचमा रोक्दै जाउँ, नरोक्दाखेरि डाइरेक्ट बोल्दा हुन्छ, रोक्दाखेरि प्रतिकारम भन्छौँ ल। यदि माम प्रतिकारम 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 अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः। अब एक साथ बोल्छौँ, त्यतिखेर प्रतिकारम अशस्त्रम भन्छौँ ल। यदि माम प्रतिकारम अशस्त्रम शस्त्रपाणयः यदि माम प्रतिकारम अशस्त्रं शस्त्रपाणयः। त्यसरी पनि भन्न सकिन्छ। यदि माम प्रतिकारम अशस्त्रम शस्त्रपाणयः यदि माम प्रतिकारम अशस्त्रं
सहस्रपाणयः धार्तराष्ट्रारणे हन्युस् धार्तराष्ट्रारणे हन्युस् धार्तराष्ट्रारणे हन्युस् धार्तराष्ट्रारणे हन्युस् धार्तराष्ट्रारणे हन्युस् धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरं भवेत् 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 धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरं भवेत् धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरं भवेत् यदि माम प्रतीकारमशस्त्रं शस्त्रपाणयः यदि मम प्रतिकारम् अशस्त्रं सहस्रपाणयः धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरं भवेत् धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरं भवेत् यदि माम प्रतीकारमशस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् यदि मम प्रतिकारमशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरं भवेत् सञ्जय उवाच सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् रथोपस्थ उपाविशत् रथोपस्थ उपाविशत् एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् उपाविशत् विसृज्य सशरं चापम् विसृज्य सशरं चापम् विसृज्य सशरं चापम् शोकसंविघ्नमानसः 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 विघ्नमानसः विसृज्य सशरं चापम् शोकसंविघ्नमानसः विघ्नमानसः एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः
एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः एवमुक्त्वार्जुनः सङ्ख्ये पस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति भन्नुहोस् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु उपनिषत्सु श्रीमद्भगवद्गीतासूपनिषत्सु भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोत्सवः प्रथमोत्सवः भनेर हामीलाई गुरुजीले सिकाउनु भएको थियो है। अर्जुन विषाद योगो नाम प्रथमोत्सवः अर्जुन विषाद योग नाम प्रथमोत्सवः ॐ गुरुदेव अब